આ પતી જાય પછી આપણે કથા બેસી છે ને. આ બેસવાનો પ્રોબ્લેમ થઈ ગયો છે, બહુ હાર્ડ પડે. નીચે આસન હોય ને, આપણે કેવી ગાડી હતી ત્યાં આગળ, એવી ગાડી જોઈએ. વાંધો ના મોકલાતો, આ જ છે ને. પછી કથા તો થશે. હું ચા બીજા થશે, હું ત્યાં બેઠો છું કે બેઠું જો ને આવ્યો છું આટલે પણ. બાજોટ લઈ લો ને, બાજોટ લઈ લો, બેસો. ચલો, કોઈ વાત નહીં. ચલો ચલો, શરૂ કરો. ઓમ વિશ્વસ્મે નમઃ, ઓમ વિષ્ણવે નમઃ, ઓમ વષટ્કારાય નમઃ, ભૂતભવ્ય ભવત્પ્રભવે નમઃ, ઓમ ભૂતકૃતે નમઃ, ઓમ ભૂતભૃતે નમઃ, ઓમ ભાવાય નમઃ, ભૂતાત્મને નમઃ, ભૂતભાવનાય નમઃ, ભૂતાત્મને નમઃ, પરમાત્મને નમઃ, મુક્તાનાં પરમાત્માય નમઃ, ઓમ અવ્યયાય નમઃ, પુરુષાય નમઃ, સાક્ષિણે નમઃ, ક્ષેત્રજ્ઞાય નમઃ, મક્ષરાય નમઃ, યોગાય નમઃ, યોગાવિદાનેત્રે નમઃ, ઓમ પ્રધાનપુરુષેશ્વરાય નમઃ, ઓમ નારસિંહ વપુષે નમઃ, ઓમ શ્રીમતે નમઃ, ઓમ કેશવાય નમઃ, ઓમ પુરુષોત્તમાય નમઃ, ઓમ સર્વાય નમઃ, ઓમ સર્વાય નમઃ, ઓમ શિવાય નમઃ, ઓમ સ્થાણવે નમઃ, ભૂતાલય નમઃ, ઓમ બુદ્ધિધીરવ્યાય નમઃ, ઓમ સંભવાય નમઃ, ઓમ ભાવાય નમઃ, ઓમ ભર્ત્રે નમઃ, ઓમ પ્રભવાય નમઃ, ઓમ પ્રભવે નમઃ, ઓમ ઈશ્વરાય નમઃ, ઓમ સ્વયંભુવે નમઃ, ઓમ સંભવે નમઃ, મારિત્યાય નમઃ, પુષ્કરક્ષાય નમઃ, મહાસુનાય નમઃ, ઓમ અનાદિવિધનાય નમઃ, ઓમ ધાત્રે નમઃ, વિધાત્રે નમઃ, ઓમ ધાતુરુત્તમાય નમઃ, ઓમ અપ્રમેયાય નમઃ, ઓમ ઋષિકેશાય નમઃ, ઓમ પદ્મનાભાય નમઃ, ઓમ અમરપ્રભવે નમઃ, વિશ્વકર્મણે નમઃ, ઓમ मनवे નમઃ, ઓમ ત્વષ્ટ્રે નમઃ, ઓમ સ્થવિષ્ઠાય નમઃ, ઓમ સ્થવિરધ્રુવાય નમઃ, ઓમ અગ્રાહ્યાય નમઃ, ઓમ શાશ્વતાય નમઃ, ઓમ કૃષ્ણાય નમઃ, ઓમ લોહિતાક્ષાય નમઃ, ઓમ પ્રતાપદનાય નમઃ, ઓમ પ્રબુદાય નમઃ, ઓમ ત્રિકુધામને નમઃ, ઓમ પવિત્રાય નમઃ, ઓમ પરમંગલાય નમઃ, ઓમ ઈશાનાય નમઃ, ઓમ પ્રાણદાય નમઃ, ઓમ પ્રાણાય નમઃ, ઓમ જ્યેષ્ઠાય નમઃ, ઓમ શ્રેષ્ઠાય નમઃ, ઓમ પ્રજાપતये નમઃ, ઓમ હિરણ્યગર્ભાય નમઃ, ઓમ ભૂગર્ભાય નમઃ, ઓમ માધવાય નમઃ, ઓમ મધુસૂદનાય નમઃ, ઓમ ઈશ્વરાય નમઃ, વિક્રમિણે નમઃ, ઓમ ધન્વિને નમઃ, ઓમ મેધાવિને નમઃ, ઓમ વિક્રમાય નમઃ, ઓમ કર્માય નમઃ, ઓમ અનુત્તમાય નમઃ, ઓમ દુરાદર્શાય નમઃ, ઓમ કૃતજ્ઞાય નમઃ, ઓમ કૃતये નમઃ, ઓમ આત્મવતે નમઃ, ઓમ સુરેશાય નમઃ, ઓમ શરણાય નમઃ, ઓમ શર્મણે નમઃ, ઓમ વિશ્વરેતસે નમઃ, પ્રજાભવાય નમઃ, ઓમ અહ્નય નમઃ, ઓમ સંવત્સરાય નમઃ, વ્યાલાય નમઃ, ઓમ પ્રત્યાય નમઃ, ઓમ સર્વદર્શનાય નમઃ, ઓમ જયાય નમઃ, ઓમ અજાય નમઃ, ઓમ સર્વેશ્વરાય નમઃ, ઓમ સિદ્ધાય નમઃ, ઓમ સિદ્ધય નમઃ, ઓમ સર્વાલય નમઃ, ઓમ અચ્યુતાય નમઃ, ઓમ વૃષાકમય નમઃ, અમે ઓમ અમેયાત્મને નમઃ, ઓમ સર્વયોગાય નમઃ, ઓમ વસવે નમઃ, ઓમ વસુમનસે નમઃ, ઓમ સત્યાય નમઃ, ઓમ સમાત્મને નમઃ, ઓમ સંમિતાય નમઃ, ઓમ સમાય નમઃ, ઓમ અમોઘાય નમઃ, ઓમ પુંડરીકાક્ષાય નમઃ, ઓમ વૃષકર્મણે નમઃ, ઓમ વૃષાકૃતે નમઃ, ઓમ રુદ્રાય નમઃ, ઓમ બહુશીર્ષે નમઃ, ઓમ બભ્રવે નમઃ, વિશ્વયોનાય નમઃ, ઓમ શુચિશ્રવસે નમઃ, ઓમ અમૃતાય નમઃ, ओम शाश्वतस्थानवे नमः, ओम वरारोहाय नमः, ओम महातपसे नमः, ओम सर्वांगाय नमः, ओम सर्वविधभावने नमः, ओम विश्वक्षेणाय नमः, जनार्दनाय नमः, वेदाय नमः, वेदविदे नमः, ओम अव्यंगाय नमः, वेदांगाय नमः, ओम वेदविदे नमः, ओम क्रतवे नमः, ओम लोकाध्यक्षाय नमः, सुराध्यक्षाय नमः, धर्माध्यक्षाय नमः, ओम त्रिकाकृताय नमः, ओम चतुरात्मने नमः, ओम चतुर्व्यूहाय नमः, चतुर्दृष्टाय नमः, चतुर्भुजाय नमः, राजेश्वराय नमः, भोजनाय नमः, भोक्त्रे नमः, वैष्णवे नमः, ओम जगदादिजाय नमः, ओम अनघाय नमः, ओम विजयाय नमः, ओम जैत्रे नमः, ओम विश्वयोनये नमः, ओम पुनर्वसवे नमः, ओम उपेन्द्राय नमः, वामनाय नमः, ओम प्रांशवे नमः, ओम अमोघाय नमः, ओम शुचये नमः, ओम ऊर्जिताय नमः, ओम अतीन्द्राय नमः, ओम संग्रहाय नमः, ओम सर्गाय नमः, ओम निर्यमाय नमः, ओम यमाय नमः, विद्याय नमः, वेद्याय नमः, सदायोगिने नमः, विरग्ने नमः, माधवाय नमः, मधवे नमः, ओम अतीन्द्रियाय नमः, महामायाय नमः, महोत्साय नमः, महाबलाय नमः, महाबुद्धये नमः, महावीर्याय नमः, महाशक्तये नमः, महाद्विजये नमः, ओम अनिर्दिश्य पुरुषे नमः, ओम श्रीमते नमः, ओम अमेयात्मने नमः, ओम महाद्विदृशे नमः, ओम महेश्वराय नमः, ओम महीभद्रे नमः, ओम श्रीनिवासाय नमः, ओम श्रांतये नमः, ओम अनिरुद्धाय नमः, ओम सुरांताय नमः, ओम गोविंदाय नमः, ओम गोविंदापदाय नमः, ओम मरीचाय नमः, ओम दमनाय नमः, ओम हंसाय नमः, ओम सुपर्णाय नमः, ओम भुजगोत्तमाय नमः, ओम हिरण्यनाभाय नमः, ओम श्रुतपसे नमः, ओम पद्मनाभाय नमः, ओम प्रजापतये नमः, ओम अम्बुधेत्यवे नमः, ओम सर्वदृशे नमः, ओम सिंहाय नमः, ओम सन्धात्रे नमः, ओम सन्धिपते नमः, ओम स्थिराय नमः, ओम अजाय नमः, ओम दुर्मर्षणाय नमः, ओम शास्त्रे नमः, विश्वरात्मने नमः, ओम सुरज्ञे नमः, ओम गुरवे नमः, ओम दुरुत्तमाय नमः, ओम दाम्ने नमः, सत्याय नमः, सत्यपराक्रमाय नमः, निमिषाय नमः, ओम अनीश्वराय नमः, ओम सर्वज्ञे नमः, वाचस्पतये नमः, ओम अग्रणीये नमः, उदारति ओम ग्रामणीये नमः, ओम श्रीमते नमः, न्यायाय नमः, ओम नेत्रे नमः, ओम समीरणाय नमः, ओम सहस्रमूर्तये नमः, विश्वात्मने नमः, ओम सहस्राक्षाय नमः, ओम सहस्रपदे नमः, ओम आवर्तनाय नमः, ओम निवृत्तात्मने नमः, ओम सर्वदाय नमः, ओम संप्रदाय नमः, ओम अहसंप्रदाय नमः, वाहनाय नमः, ओम अनिलाय नमः, ओम धरणीधराय नमः, ओम सुप्रसादाय नमः, ओम शरणागते नमः, ओम विश्वरूपे नमः, विश्वभुजे नमः, विभवे नमः, ओम सद्गुरे नमः, ओम सत्कृताय नमः, ओम साधवे नमः, ओम धर्मवे नमः, ओम नारायणाय नमः, ओम नराय नमः, ओम वसुद्याय नमः, ओम अमोदप्रात्मने नमः, ओम सिद्धसंकल्पाय नमः, ओम सिद्धिदाय नमः, ओम वृषाय नमः, ओम वृषभाय नमः, विष्णवे नमः, वृषपर्वणे नमः, वृषोदराय नमः, वर्धनाय नमः, वर्धमानाय नमः, विविक्ताय नमः, धृतसागराय नमः, ओम सुभुजाय नमः, दुर्धराय नमः, वाग्मिने नमः, महेन्द्राय नमः, वासुदेवाय नमः, वसवे नमः, अनेकरूपाय नमः, ओम बृहद्रूपाय नमः, ओम सुविष्टाय नमः, ओम प्रकाशाय नमः, ओम ओजस्तेजस्विधराय नमः, ओम प्रकाशात्मने नमः, ओम प्रतापनाय नमः, ओम वृद्धाय नमः, ओम स्पष्टाक्षराय नमः, मंत्राय नमः, रुद्रांशे नमः, महाभास्करद्विते नमः, ओम अमृतासुभवाय नमः, ओम भानवे नमः, ओम श्रीधरे नमः, सुरेश्वराय नमः, ओम औषधाय नमः, ओम जगदसेवे नमः, ओम सत्यधर्मपराक्रमाय नमः, ओम भूतभव्यभवनाय नमः, ओम पवनाय नमः, ओम पावनाय नमः, ओम मंगलाय नमः, ओम कामाग्ने नमः, ओम कामकृते नमः, ओम कांताय नमः, ओम कामाय नमः, ओम कामप्रदाय नमः, ओम प्रभवे नमः, ओम युगाधिकृतये नमः, ओम युगावर्ताय नमः, ओम नैकधर्माय नमः, ओम महासनाय नमः, अदृश्याय नमः, व्यक्तरूपाय नमः, ओम सहस्रजिते नमः, ओम अनंतजिते नमः, विष्टाय नमः, ओम वशिष्ठाय नमः, ओम शिष्टाय नमः, ओम सुगंधिने नमः, ओम नवसाय नमः, ओम वृषाय नमः, ओम दुरोधने नमः, ओम दुरोधकृते नमः, विश्वभावे नमः, ओम महेन्द्राय नमः, ओम अच्युताय नमः, ओम पृथ्वीराय नमः, प्राणाय नमः। ओम प्राणदाय नमः, ओम वासवानुजाय नमः, ओम अपामुदये नमः, ओम अधिष्ठानाय नमः, ओम प्रमदाय नमः, ओम प्रतिष्ठिताय नमः, ओम स्कंदाय नमः, ओम स्कंदधराय नमः, ओम ध्रुवाय नमः, ओम वरदाय नमः, ओम वायुवाहनाय नमः, ओम वासुदेवाय नमः, ओम बृहद्भानवे नमः, ओम आदिदेवाय नमः, ओम पुरंदराय नमः, ओम अशोकाय नमः, ओम धारणाय नमः, ओम ताराय नमः, ओम शूराय नमः, ओम शौर्ये नमः, ओम जनेश्वराय नमः, ओम अनुकूलाय नमः, ओम सदावरदाय नमः, ओम पद्मिने नमः, ओम पद्मनिरीक्षणाय नमः, ओम पद्मनाभाय नमः, ओम अरविन्दाक्षाय नमः, ओम पद्मगर्भाय नमः, ओम शरीररोदय नमः, ओम महद्दये नमः, ओम वृद्धाय नमः, ओम वृद्धात्मने नमः, ओम महाक्षाय नमः, ओम गरुड़ध्वजाय नमः, ओम अतुलाय नमः, ओम शरभाय नमः, ओम भीमाय नमः, ओम शमयगणाय नमः, ओम हरिहरये नमः, ओम सर्वलक्षणलक्षण्याय नमः, ओम लक्ष्मणे नमः, ओम समितिजाय नमः, ओम वीक्षणाय नमः, ओम रोहिदाय नमः, ओम मार्गाय नमः, ओम दीयाय नमः, ओम दयाय नमः, ओम मनीयाय नमः, ओम महीधराय नमः, ओम महाभागाय नमः, ओम वेगवते नमः, ओम ईदशनाय नमः, ओम उद्भवाय नमः, ओम शोभनाय नमः, ओम देवाय नमः, ओम गर्भाय नमः, ओम परमेश्वराय नमः, ओम करणाय नमः, ओम कारणाय नमः, ओम गरदे नमः, ओम विगरदे नमः, ओम गहनाय नमः, ओम गुहाय नमः, ओम विवशाय नमः, ओम व्यवसानाय नमः, ओम संसाराय नमः, ओम सारदाय नमः, ओम ध्रुवाय नमः, ओम परदये नमः, ओम परवष्टाय नमः, ओम दुष्टाय नमः, ओम उष्टाय नमः, ओम शुभाक्षराय नमः, ओम रामाय नमः, ओम विरामाय नमः, वीरजशे नमः, ओम मार्गाय नमः, ओम दीयाय नमः, ओम दयाय नमः, ओम अनियाय नमः, ओम वीराय नमः, ओम शक्तिमदां श्रेष्ठाय नमः, ओम धर्माय नमः, ओम धर्मविदुत्तमाय नमः, वैकुंठाय नमः, ओम पुरुषाय नमः, ओम प्राणाय नमः, ओम प्राणाय नमः, ओम पृथ्वी नमः, ओम हिरण्यगर्भाय नमः, ओम शत्रुघ्नाय नमः, ओम व्याप्ताय नमः, ओम वायवे नमः, ओम अदक्षयाय नमः, ओम रतवे नमः, ओम सुदर्शनाय नमः, ओम कालाय नमः, ओम परमेश्वरे नमः, ओम परिग्रहाय नमः, ओम उग्राय नमः, ओम संवत्सराय नमः, ओम दक्षाय नमः, ओम विश्रामाय नमः, ओम विश्वदक्षिणाय नमः, विस्ताराय नमः, ओम सावरसारवे नमः, ओम प्रमाणाय नमः, ओम अभयवीराय नमः, ओम रथाय नमः, ओम अनंताय नमः, ओम महाघोषाय नमः, ओम महाभोगाय नमः, ओम महाधनाय नमः, ओम निर्विघ्नाय नमः, ओम सदावरष्टाय नमः, ओम अभुवे नमः, ओम धर्मयुगाय नमः, ओम महामखाय नमः, ओम नक्षत्रदेवे नमः, ओम नक्षत्रणे नमः, ओम क्षमाय नमः, ओम श्यामाय नमः, ओम सविघ्नाय नमः, ओम यज्ञाय नमः, ओम ज्याय नमः, ओम महेज्याय नमः, ओम क्रतवे नमः, ओम सतराय नमः, ओम शताब्दये नमः, ओम सर्वदर्शिने नमः, ओम विमुक्तात्मने नमः, ओम सर्वज्ञाय नमः, ओम ज्ञानवत्वाय नमः, ओम शुभदाय नमः, ओम सुमुखाय नमः, ओम सूक्ष्माय नमः, ओम शुभदाय नमः, ओम सुदर्भे नमः, ओम मनोहराय नमः, ओम जितक्रोधाय नमः, ओम वीरवाहवे नमः, ओम विदारणाय नमः, ओम वामनाय नमः, ओम व्यवसाय नमः, ओम व्याप्तिने नमः, ओम दैकात्मने नमः, ओम दैककर्मकृते नमः, ओम वत्सराय नमः, ओम वत्सलाय नमः, ओम वत्सले नमः, ओम रत्नगर्भाय नमः, ओम धरेश्वराय नमः, ओम धर्मरूपे नमः, ओम धर्मकृते नमः, ओम धर्मिणे नमः, ओम शते नमः, ओम असने नमः, ओम शराय नमः, ओम अक्षराय नमः, ओम अभिज्ञात्रे नमः, ओम सहस्रांतवे नमः, विधात्रे नमः, ओम मृदलक्षणाय नमः, ओम गवस्त्रियवे नमः, ओम सस्वलाय नमः, ओम सिंहाय नमः, ओम महेश्वराय नमः, ओम आदिदेवाय नमः, ओम महादेवाय नमः, ओम देवेशाय नमः, ओम देवगुरुगुरवे नमः, ओम उत्तराय नमः, ओम ओम गोपदये नमः ओम गुप्ते नमः ओम ज्ञानगुह्याय नमः ओम पुरातनाय नमः ओम शरीरभूतभूते नमः ओम पुत्रे नमः ओम कवीन्द्राय नमः ओम पुरदक्षिणाय नमः ओम सोमाय नमः ओम अमृतवाय नमः ओम सोमाय नमः ओम पुरजिते नमः ओम पुरषत्तमाय नमः ओम विजयाय नमः ओम जयाय नमः ओम सत्यसंताय नमः ओम द्वादशाय नमः ओम जातवनापदये नमः ओम शिवाय नमः ओम विनयतां साक्षिणे नमः ओम मुकुंदाय नमः ओम विक्रमाय नमः ओम भोगिधये नमः ओम अनंतात्मने नमः ओम महोदधिशाय नमः अंतकाय नमः ओम अजाय नमः ओम महारहाय नमः ओम स्वाभ्याय नमः ओम जितामित्राय नमः ओम प्रमोदनाय नमः ओम आनंदाय नमः ओम वृंदाय नमः ओम सत्यधर्माय नमः ओम त्रिविक्रमाय नमः ओम महिषवीराचार्याय नमः ओम कृतज्ञाय नमः ओम मेदिनीपदये नमः ओम त्रिपदाय नमः ओम त्रिसादक्षाय नमः ओम महादुर्गाय नमः ओम महाकृतान्तरे नमः ओम महावराहाय नमः ओम गोविंदाय नमः ओम सुजीर्णाय नमः ओम गणदाग्रे नमः ओम गुह्याय नमः ओम गभीराय नमः ओम गहनाय नमः ओम गुप्ताय नमः ओम चक्रगदाय नमः ओम वेदसे नमः ओम स्वाताय नमः वरजिताय नमः ओम कृष्णाय नमः ओम द्रणाय नमः ओम शंकरगणाय नमः वच्युताय नमः ओम वरुणाय नमः ओम वामनाय नमः ओम वृक्षाय नमः ओम पुष्कराक्षाय नमः ओम महामनसे नमः ओम भगवते नमः ओम भगवने नमः ओम आनंदिने नमः ओम मनमालिने नमः ओम हलायुधाय नमः ओम आदित्याय नमः ओम ज्योतिरादित्याय नमः ओम सहिष्णुवे नमः ओम गतिसतमाय नमः ओम सुधर्मने नमः ओम कंठवर्जवे नमः ओम दारुणाय नमः ओम धरणवृताय नमः ओम दिवसभूषे नमः ओम सर्वदशज्ञाय नमः ओम आदिश्वदे नमः ओम दिशान्ते नमः ओम श्यामगाय नमः ओम शान्ते नमः ओम निर्वाणाय नमः ओम वेगजाय नमः ओम विगजय नमः ओम धर्यासुदे नमः ओम शमाय नमः ओम शान्ताय नमः ओम निष्ठाय नमः ओम शान्ताय नमः ओम नारायणाय नमः ओम शिवांगाय नमः ओम शांतिदाय नमः ओम कष्टे नमः ओम बोधाय नमः ओम कवलेयाय नमः ओम गोहिताय नमः ओम गोपदे नमः ओम गुप्ते नमः ओम वृषभाक्षाय नमः ओम षट्प्रियाय नमः हरिवर्धने नमः ओम निवृतात्मने नमः ओम शंकरत्रय नमः ओम शिवकृते नमः ओम शिवाय नमः ओम वत्सवक्षसे नमः ओम श्रीवासाय नमः ओम श्रीमदे नमः ओम श्रीमदवराय नमः ओम श्रीदाय नमः ओम श्रीशाय नमः ओम श्रीनिवासाय नमः ओम श्रीधराय नमः ओम श्री वामनाय नमः ओम श्रीधराय नमः ओम श्रीकराय नमः ओम श्री यसे नमः ओम श्रीमदे नमः ओम लोकत्रयसृजाय नमः ओम शक्षाय नमः ओम शंकाय नमः ओम सदानंदाय नमः ओम नंदिने नमः ओम सर्वज्योतिगणेश्वराय नमः ओम विद्यात्मने नमः ओम विद्यात्मने नमः ओम सकृतये नमः ओम शक्तिसंसाय नमः ओम उदीरणाय नमः ओम सर्वतचक्षुषे नमः ओम मनीषाय नमः ओम पुरुषाय नमः ओम शाश्वस्थिराय नमः ओम ऋषियाय नमः ओम भूतये नमः ओम विशुकाय नमः ओम शोकनाशनाय नमः ओम अरिजिष्णवे नमः ओम अरिजिताय नमः ओम कुंभाय नमः ओम विशुद्धात्मने नमः ओम विशुद्धराय नमः ओम अनिरुद्धाय नमः ओम कृत्युम्नाय नमः ओम विक्रमाय नमः ओम भोरिजाय नमः ओम कालग्ने नमः ओम वीराय नमः ओम शौर्याय नमः ओम सृजनेश्वराय नमः ओम त्रिलोकात्मने नमः ओम त्रिलोकेशाय नमः ओम केशवाय नमः ओम केशग्ने नमः ओम हरे नमः ओम कामदेवाय नमः ओम कामबालाय नमः ओम कामिने नमः ओम कान्ताय नमः ओम दृढागमाय नमः ओम अनन्दिसवपुषे नमः ओम विष्णवे नमः ओम वीराय नमः ओम अनन्ताय नमः ओम धनञ्जयाय नमः ओम ब्रह्मण्याय नमः ओम ब्रह्मकृतये नमः ओम ब्रह्मणे नमः ओम ब्रह्मणे नमः ओम ब्रह्मविवर्धनाय नमः ओम ब्रह्मविदे नमः ओम ब्राह्मण्याय नमः ओम ब्रह्मणे नमः ओम ब्रह्मयज्ञाय नमः ओम ब्राह्मणप्रियाय नमः ओम महाक्रमाय नमः महाकर्मणे नमः ओम महातेजसे नमः ओम महोदगाय नमः ओम महाक्रतवे नमः ओम महायज्वने नमः ओम महायज्ञाय नमः ओम महाहविषे नमः ओम स्तव्याय नमः ओम स्तवप्रियाय नमः ओम स्तोत्राय नमः ओम स्तुतये नमः ओम स्तोत्रे नमः ओम सूत्राय नमः ओम स्तोत्रे नमः ओम रणप्रियाय नमः ओम पूर्णाय नमः ओम बोधयित्रे नमः ओम पुण्याय नमः ओम पुण्यकीर्ते नमः ओम अनायमयाय नमः ओम मनुजवाय नमः ओम जलशंकराय नमः ओम वसुदेवसे नमः ओम वसुप्रदाय नमः ओम वसुप्रदाय नमः वासुदेवाय नमः। वासवे नमः ॐ वसुमनसे नमः ॐ हविषे नमः ॐ सद्गतये नमः ॐ सत्कृते नमः ॐ सत्ताय नमः ॐ सद्भूते नमः ॐ सत्यपरायणाय नमः ॐ सूर्यसेनाय नमः ॐ यदुश्रेष्ठाय नमः ॐ षण्डिवासाय नमः ॐ सूर्यगुणाय नमः ॐ भूतावासाय नमः वासुदेवाय नमः ॐ सर्वासुनिलयाय नमः ॐ अनलाय नमः ॐ दर्पग्ने नमः ॐ दर्पदाय नमः ॐ दृप्ताय नमः ॐ दुर्धराय नमः ॐ अपराजिताय नमः ॐ विश्वमूर्तये नमः ॐ महामूर्तये नमः ॐ दीप्तमूर्तये नमः ॐ मूर्तिमूर्तये नमः ॐ अनेकमूर्तये नमः ॐ अव्यक्ताय नमः ॐ शतमूर्तये नमः ॐ शताननाय नमः ॐ एकाय नमः ॐ नेकाय नमः ॐ शवाय नमः ॐ काय नमः ॐ कस्मै नमः ॐ यस्मै नमः ॐ तस्मै नमः ॐ बलमन्तमाय नमः ॐ लोकबन्धवे नमः ॐ लोकनाथाय नमः ॐ माधवाय नमः ॐ भक्तवत्सलाय नमः ॐ सुवर्णाय नमः ॐ हेमाङ्गाय नमः ॐ बलङ्गाय नमः ॐ चन्दनाङ्गिने नमः ॐ विलग्ने नमः ॐ विषमाय नमः ॐ शून्याय नमः ॐ धृताश्रे नमः ॐ अचलाय नमः ॐ चलाय नमः ॐ अमान्याय नमः ॐ मानदाय नमः ॐ मान्याय नमः ॐ लोकस्वामिने नमः ॐ त्रिलोकद्रोणे नमः ॐ सुमेधसे नमः ॐ मेधसाय नमः ॐ धन्याय नमः ॐ सत्यमेधसे नमः ॐ धराधराय नमः ॐ तेजोपुरुषाय नमः ॐ दिदितराय नमः ॐ सर्वशस्त्रप्रतापराय नमः ॐ प्रग्रहाय नमः ॐ निग्रहाय नमः ॐ व्यग्राय नमः ॐ नेकशृङ्गाय नमः ॐ गदागजाय नमः ॐ चतुर्मूर्तये नमः ॐ चतुर्वाहवे नमः ॐ चतुर्व्यूहाय नमः ॐ चतुर्गताय नमः ॐ चतुरात्मने नमः ॐ चतुर्भावाय नमः ॐ चतुर्विधे नमः ॐ एकपदे नमः ॐ समावर्ताय नमः ॐ अनिर्वात्मने नमः ॐ दुर्जयाय नमः ॐ दुर्विक्रमाय नमः ॐ दुर्लभाय नमः ॐ दुर्गमाय नमः ॐ दुर्गाय नमः ॐ दुरावासाय नमः ॐ दुराधिग्ने नमः ॐ शुभङ्गाय नमः ॐ लोकसारङ्गाय नमः ॐ सुदन्तवे नमः ॐ दन्तुवर्धनाय नमः ॐ इन्द्रकर्मणे नमः महाकर्मणे नमः ॐ कृतकर्मणे नमः ॐ कृतागमाय नमः ॐ उद्भवाय नमः ॐ सुन्दराय नमः ॐ सुन्दाय नमः ॐ सुरोचनाय नमः अमरताय नमः वाजसाय नमः ॐ शृङ्गिणे नमः ॐ जयन्ताय नमः ॐ सर्वविच्चये नमः ॐ सुरनायकवे नमः ॐ अक्षोभ्याय नमः ॐ सर्ववागीश्वरेश्वराय नमः ॐ महारदाय नमः महाकर्ताय नमः ॐ महाभूताय नमः ॐ महानिधये नमः ॐ कुमुदाय नमः ॐ कुन्दराय नमः ॐ कुन्दाय नमः ॐ वर्जन्याय नमः ॐ पावनाय नमः ॐ पवनाय नमः ॐ अनिलाय नमः ॐ अमृताचाय नमः ॐ अमृतवक्षे नमः ॐ सर्वज्ञाय नमः ॐ सर्वतोमुखाय नमः ॐ सुलभाय नमः ॐ सिद्धाय नमः ॐ शत्रुजिते नमः ॐ शत्रुदापनाय नमः ॐ निर्योध्याय नमः ॐ नमः ॐ स्वस्थानाय नमः ॐ चाणुरात्रनिसूदनाय नमः ॐ सहस्रार्जिसे नमः ॐ सप्तजीवाय नमः ॐ सप्तवेदसे नमः ॐ सप्तवाहनाय नमः अमूर्ताय नमः ॐ अनघाय नमः ॐ अजित्याय नमः ॐ भयक्रीडे नमः ॐ भयनाशनाय नमः ॐ अणवे नमः ॐ बृहते नमः ॐ कृशाय नमः ॐ स्थूलाय नमः ॐ गुरुभृते नमः ॐ निर्गुण्याय नमः महते नमः ॐ अधृताय नमः ॐ स्वास्थ्याय नमः ॐ रामञ्जनाय नमः ॐ वंशवर्धनाय नमः ॐ बालवृते नमः ॐ गदिदाय नमः ॐ योगिने नमः ॐ योगीशाय नमः ॐ सर्वकामदाय नमः ॐ आश्रमाय नमः ॐ श्रमणाय नमः ॐ क्षामाय नमः ॐ सुपर्णाय नमः ॐ वायुवाहनाय नमः ॐ धनुर्धराय नमः ॐ धनुर्वेदाय नमः ॐ दण्डाय नमः ॐ दमयित्रे नमः ॐ दवाय नमः ॐ अपराजिताय नमः ॐ सर्वसाय नमः ॐ नियन्त्रे नमः ॐ नियमाय नमः ॐ अमयाय नमः ॐ शत्रुवदे नमः ॐ सात्विकाय नमः ॐ सत्याय नमः ॐ सत्यधर्मपरायणाय नमः ॐ अभिप्रायाय नमः ॐ प्रियार्हाय नमः ॐ आल्हाय नमः ॐ प्रियकृते नमः ॐ प्रियवर्धनाय नमः ॐ व्यायकृते नमः ॐ ज्योतिषे नमः ॐ सूर्याय नमः ॐ हुतभुजे नमः ॐ विभवे नमः ॐ रवये नमः ॐ विलोचनाय नमः सूर्याय नमः सवित्रे नमः ॐ रविलोचनाय नमः ॐ अनन्ताय नमः ॐ हुतभुजे नमः ॐ भोक्त्रे नमः ॐ सुखदाय नमः। ओम भेकजाय नमः, ओम अग्रजाय नमः, ओम अरिन्वेणाय नमः, ओम सुदासने नमः, ओम लोकाधिष्ठाय नमः, ओम अद्भुताय नमः, ओम सनातनाय नमः, ओम सदासत्तमाय नमः, ओम कपिलाय नमः, ओम कपाय नमः, ओम अव्ययाय नमः, ओम स्वस्तिदाय नमः, ओम स्वस्तिकृताय नमः, ओम स्वस्ताय नमः, ओम स्वस्तिभुजे नमः, ओम स्वस्तिलक्षणाय नमः, ओम अरुद्राय नमः, ओम कुंडलिने नमः, ओम चक्रिणे नमः, ओम विक्रमे नमः, ओम ऊर्जितशासनाय नमः, ओम शब्दाधिकाय नमः, ओम शब्दसाय नमः, ओम श्री श्रीराय नमः, ओम सर्वजीराय नमः, ओम अक्रूराय नमः, ओम बेसराय नमः, ओम दक्षाय नमः, ओम दक्षिणाय नमः, ओम क्षमिणम्बराय नमः, ओम विलोत्तमाय नमः, ओम विधवयाय नमः, ओम पुण्यश्रवणकीर्तनाय नमः, उत्तरणाय नमः, ओम दुष्कृतिघ्ने नमः, ओम पुण्याय नमः, ओम दुःस्वप्ननाशनाय नमः, ओम विलग्ने नमः, लक्षणाय नमः, ओम सत्ताय नमः, ओम जीवनाय नमः, ओम परवस्थिताय नमः, ओम अनंतरूपाय नमः, ओम अनंतश्रीये नमः, ओम जितमन्यवे नमः, ओम भयापहाय नमः, ओम चतुरस्राय नमः, ओम गभीरात्मने नमः, गिरीशाय नमः, ओम व्याधिशाय नमः, दीशाय नमः, अनादिने नमः, ओम भूर्भुवाय नमः, ओम लक्ष्मीये नमः, ओम सुविधाय नमः, ओम रुचिरांगाय नमः, ओम जननाय नमः, ओम जनजन्मदे नमः, ओम भीमाय नमः, ओम भीमपराक्रमाय नमः, ओम आधारलिलाय नमः, ओम धात्रे नमः, ओम पुष्पहासाय नमः, ओम प्रजागराय नमः, ओम ऊर्ध्वगाय नमः, रत्पदाचाराय नमः, प्राणदाय नमः, ओम प्रणवाय नमः, ओम प्राणाय नमः, ओम रमाणाय नमः, ओम प्राणलिलाय नमः, ओम प्राणभृते नमः, प्राणजीवनाय नमः, ओम तत्वाय नमः, ओम तत्वविदे नमः, ओम एकात्मने नमः, ओम जन्ममृत्युजराधिकाय नमः, ओम भूर्भुवस्सवे नमः, ओम ताराय नमः, ओम सवित्रे नमः, ओम प्रपितामहाय नमः, ओम यज्ञाय नमः, ओम यज्ञपदे नमः, ओम यज्जीवने नमः, ओम यज्ञांगाय नमः, यज्ञवाहनाय नमः, यज्ञमृते नमः, यज्ञकृते नमः, ओम यज्ञिने नमः, ओम यज्ञभुजे नमः, ओम यज्ञसाधनाय नमः, ओम यज्ञान्तकृते नमः, यज्ञवीयाय नमः, ओम अनंताय नमः, ओम अन्नदाय नमः, ओम आत्मयोनये नमः, ओम स्वयंजाताय नमः, ओम वैखायनाय नमः, ओम सामगायनाय नमः, ओम देवकीनंदनाय नमः, ओम सुरक्षणे नमः, ओम क्षितिजाय नमः, ओम पापनाशनाय नमः, ओम शङ्खभृते नमः, ओम नन्दगिरे नमः, ओम चक्रिणे नमः, ओम सार्गध्वजिने नमः, ओम गदाधराय नमः, ओम गदागमानाय नमः, ओम क्षुभ्याय नमः, ओम सर्वप्रहरण नमः। नमः। सर्व।